गणपतिगवामहे कविं कवीनाम् उपमश्रवस्तवम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान् शृण्वन्नो दिविशीलसाधनम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसारिगे शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते ॐ स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्षो अरिष्टनेमी स्वस्ति नो बृहस्पतिर्दधातु ॐ श्रिये जातश्रिया निर्याय श्रियं वयो जरितृभ्यो ददाति श्रियं वसान अमृतत्वमायं भवन्ति सत्या समिधामि दद्रौ श्रिय एवैनन्तश्रिया मा ददाति सन्ततमृषावषट्कृत्यं सन्तत्यै सन्धीयते प्रजया पशुभिर्य एवं वेद ॐ यस्मिन् ब्रह्मा भययत् सर्वमेतत् अमुञ्च लोकमिदमुच सर्वं तन्नो नक्षत्रमविद्विजित्य श्रियन्दधात्वरुणीयमानम् अहे बुद्धियमन्त्रं मे गोपाय यं ऋषयस्त्रैविधा विदुः ऋचः सामानीयजुगोषि सा हि श्रीरमृता सताम् ॐ भद्रं करणे विश्रुणुयाम देवा भद्रं पश्येमाक्षवीर्ययत्राः स्थिरैरङ्गैः सुष्ठुभागसस्तु नुभिः व्यशेम देवहितं यदायुः ॐ शान्ति शान्ति शान्तिः मान्यवरांचे मनपूर्वक आभार मुंबईच्या